प्रणाम करते स्वामी। नारायण। जी नागतः भवताम् इदानीं नागतः स्वामी। भवान् किं कृतक्षणः इदानीं तु अत्र उपस्थीयताम्। नारायण नारायण। जी सर। भवतां PDF इत्यस्मिन् भवतां मेल् इत्यस्मिन् जी एकः ग्रन्थः आगतः। जी स्वामिपद। किं नाम त्रिपुरा रहस्यज्ञानखण्डम्। जी स्वामिपद। त्रिपुरा रहस्यज्ञानखण्डं भवता ज्ञानखण्डः पठिता श्राव्यते, वयं श्रोष्यामः। तस्य टिप्पणं कश्चित् नारायणभट्टप्रणीता टिप्पणी अपि वर्तते, व्याख्यानं। जी स्वामिपद। जी जी प्राप्तम्। अहम् अन्वेषयामि स्वामिपद। ये वाट्सएप मध्ये मया प्रेषितम्। अच्छा अच्छा। वाट्सएप मध्ये प्रेषितम्। जी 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 स्वामिपद। अस्मिन् योगतन्त्र इत्यस्मिन् स्वामिपद। आम् आम् आम्। जी स्वामिपद। तस्य अच्छा किञ्चित् यतोहि पाठ्यक्रमे वर्तते, अत एव अच्छा परिशील्यते। स्वामिपद। किञ्चित् अर्धघटिकां यावत् भवतां पाठः चलिष्यति। जी स्वामिपद। त्रिपुरा रहस्यं ज्ञानखण्डं श्रीनिवास भट्ट विरचित तात्पर्य दीपिका व्याख्या संवलितम्। तत्र व्याख्यायाः केवलं दुरूहस्थलानाम् एव तत्र विचारः क्रियते अस्माभिः। केवलं पठ्यते। इदानीं मालिनी विजयवार्तिकं चलति। श्रीकंठ चतुस्सूत्री चलति। चतुस्सूत्री अत्र अद्य प्रथमसूत्रं समापयिष्यामः। जी स्वामिपद।
ओम श्री नमः। किंचित जी, मम हाँ। पाठानंतर तदनंतर अच्छा जी, जी स्वामी पद। श्रीनाथादिगुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धौघं वटुकत्रयं पदयुगं दूतीक्रमं मण्डलं वीरान् द्व्यश्च चतुष्कषष्टिनवकं वीरावली पञ्चकं श्रीमन्मालिनीमन्त्रराजसहितं वन्दे गुरोर्मण्डलम्। दिवाकरमाभाग ग्रन्थः जी वर्तते स्वामी जी। ग्रन्थः वर्तते ग्रन्थः PDF मध्ये वर्तते स्वामी। अच्छा इदं त्रिपुरा रहस्यं वर्तते। न त्रिपुरा रहस्यमपि वर्तते और अत्र सर्वादौ मालिनी विजयः मालिनी विजयम् इत्यस्य 40 मिनट् फलानि जी यावत् एकैकं वदिष्यामः। कामं कामेषु योजयेत्। ये बहुधा एकवारं पृष्टमासीत् जी स्वामी तत्र पद। दीक्षयेत् हाँ, पञ्चवर्णान् पंचवर्ण। तत्र पञ्चवर्णान् जी अत्र स्वामी पद। ये कालपाद इति तन्त्रे एवं लिखितं यथोक्तं कालपादादौ दीक्षयेत् श्वपचान् इति हम्म, क्वचित् स्वपदान् अपि इत्यपि पाठभेदः। अच्छा चिदुन्मेषादिकः पञ्च या पूर्वं प्रागभेदतः। जी स्वामी। अत्र जी तैस्ते क्रियाकलापैश्च लभ्यते परमं फलम् अत एवास्ति संहार सदृशां संहार दृशां कौलिकी अपि यह दृक्। संहार दृशां संहारे तो अव्यक्त जी प्रत्ययायां तत्र शपच ब्राह्मण शपचः अव्यक्ते सर्वेपि नाना जातीय तण्डुलपिष्टवत् एकाकारतां प्राप्नुवन्ति अव्यक्ते। तो तत्र हाँ हाँ। वर्णादिभेदः न भवति। अतः एव जी जी दीक्षयेत् स्वामी पद। श्वपचानिति चिदुन्मेषाः चिदुन्मेषादिका पञ्च या पूर्वं प्रागभेदतः। अत्रापि तस्य प्रसङ्गः आगतः। तो अत्र जी केवलं दीक्षामात्रे एतेषाम् अधिकारः। जी ये एकान्ततः भावम् इच्छन्ति सव्यापसव्ये तु नास्ति। अवैदिके जी जी। अवैदिके अच्छा अच्छा। पक्षे एतेषाम् अधिकारः अस्ति, किन्तु इमेपि तद्वत् पुनः एभ्यः साधिकारा दीक्षा एतेषां न भवति। अच्छा मायेयवर्णसन्दृप्तः आज शास्त्रार्थो नायमागतः अन्तःसारविधोधैक परवाङ्मयवर्णकः अकृत्रिम परावेश मूलसंस्कार संस्कृतः शास्त्रार्थो लौकिकान्तोऽस्ति सप्तत्रिंशे परे विभौ। अत्र कश्चित् शास्त्रार्थः चलति स्म। ये भवता स्मर्यते दिवाकर जी वयं को आसम्। जी स्वामी जी।
दृष्टानुश्राविको श्राविकार्थौघ वैतृष्ण्ये वशता धियः तत्परं पुरुषख्यातेर्वैतृष्ण्यं गुणवैतृष्ण्यमित्यपि नन्वकाण्डेऽपि पृच्छामः किञ्चित् यदि न कुप्यते किमकाण्डभेदकाण्डघटावधौ ये तत्र ये वादी उक्ति प्रत्युक्ति वादी खंडन मंडनादि प्रसंगः वर्तते तर्हि संविधेयं शुद्धा स्वभावादेव चेत् कथम अशुचिभ्योऽपि भोगेभ्यो स्पृहयते तमाम। ये संवित यदि शुद्धः स्वभावादेव शुद्धा संवित तर्हि अशुचिभ्यो भोगेभ्यो रसात् स्पृहा कथं भवति न सा स्पृहयत इति। ननु अविस्मृतिशीलत्वाभिमानः क्वाधुनागतः। वादी ये सिद्धांती तम आक्षिपति कि ननु अविस्मृतिशीलत्वाभिमानः क्वाधुनागतः यत्त्वया भृशं ये वादिनाः एतेषां मते ये नैयायिकादयः सर्वे बुद्धितत्त्वे प्रतिष्ठिता भवन्ति, बुद्धितत्त्वपरिवृता भवन्ति। तो एभ्यः इमे प्रत्याक्षिप्यन्ते यत् अविस्मृतिशीलत्वाभिमानः तव क्व गतः अलं वा बुद्ध्युपालब्धैरुक्तमेतद् उक्तम् अपि एतदुच्यते। तत् शुद्धे संविधि रागः स्पृहता कथं न भवति इति अस्माभिः असकृत उक्तम् अपि पुनः यतो हि त्वं तव प्रज्ञामान्द्यं वर्तते तो पुनः प्रबोध्यते। स्वभावादेव संवित्तिः प्रकाशः परमार्थिका विश्वावभास योगेन भाति इति विपश्चितम्। अतश्च संविदो देव्या विश्वस्मिन् भावमण्डले स्वात्मन्येवोच्छलत्वम् किं खण्डनादपि जायते। इस संवित प्रकाश परमार्थिका परमार्थतः संवितः विमर्श रूपिण्याः प्रकाश एव स्वभावः यद्वा विश्वावभास योगेन भाति इति विपञ्चितम्। अत्र विपञ्चितं विस्तीर्णं वा पचि विस्तारे विपञ्चितं पचि विस्तारे इत्यस्मात् निष्पद्यते। जी अभी पंचम विविधैः प्रपंचितम बहुधा प्रपंचितम इति। बहुधा प्रपंचितम विश्वावभास योगेन भाति इति ही विपंचितम। तो स्वतः प्रकाश स्वभावादेव प्रकाश परमार्थिका संवित् विश्वस्य अवभास योगेन नानाविधा प्रतीयते। अतश्च संविदो देव्या विश्वस्मिन् भावमण्डले स्वात्मन्येव उच्छलत्वं किं खण्डनादायि जायते। तो स्वात्मन्येव यत् उच्छलत्वं भवति स्वस्मिन् स्वात्मस्वभित्तौ कलति धरणी आशिवान्तं जगद्या इति स्पंद शास्त्रस्य मंगलाचरणे वर्तते। स्वस्मिन्नेव स्वात्मन्येव उच्छलत्वं भवति तस्मिन् खण्डत्वं तेन सखण्डत्वं न प्रसज्यते संविदः। यदापि परमेशान शक्त्या भेदो वभास्यते तदापि संविद भावेषु धावति इति विचित्यते। यदानीं तत्र भेदस्य केवलम् अवभासनम् एव तत्र भवति यदानीमपि भेदस्य अवभासनं भवति तदानीं संविद भावेषु धावति इति विचित्यते। संविद यथा भावेषु धावति नाम अंतःकरणावच्छिन्ना संवित् नेत्रादिद्वारेण निर्गम्य घटादीन् व्याप्नोति तद्वत् धावति इति विचित्यते। यथा लोष्टरथज्वालाश्वासकुम्भव्यस्थितिः धराम्बुधिमहातेजः समीरानन्तखात्मतां यात्येवमिति रूपेयं संविद सोच्छलिता क्रमात् संविद रूप सजातीयान् भावानेवानुधावति। लोष्ट हृद ज्वाला श्वास कुंभ आकाश इत्यादीनां यथा यात्येवमिति रूपेयं संविद सोच्छलित क्रमात् मितिरूपा मितिर्भवति मानमितिरूपा मानं भवति मितिरूपा मानरूपा संवित उच्छलित संवित सोच्छलित क्रमात् आत्मना उच्छलन क्रमेण स्वसंविद रूप जातीयान् भावान् एव अनुधावति। स्वसंवित रूप तो यतो हि संवित तत्तत् भावेषु तादात्म्यमापन्नाः सजातीयान् भावान् एव अनुधावति। न्यरूप्यत तथा चैतत् केनापि परमेशिना निम्नं तडागपानीयं
कः प्रवर्तयितुं क्षमः। तो तत् स्वरसतोऽपि न्यरूपत् तथा चैतत् केनापि परमेशिना निम्नं तडागपानीयं तडागादौ यदि जलं निम्नं भवति, स्तरं निम्नं भवति, तो तत् केनापि प्रवर्तयितुं न शक्यते। किन्तु तस्मिन्नेव तडागे यदानीं जलं पूर्णं भवति तदानीं तस्य प्रवाहः सर्वतोमुखाः भवति। ननु किं कांश्चिदेव इत्थं सैषा स्वनियतेर्बलात् इत्थं धावति तच्चास्य रागतत्त्वात्मकं वपुः। पुरा यत् प्रतिज्ञातं यत् संवित् स्वजातीयान् प्रति धावति अनुधावति, तो तस्य उपोद्बलकत्वेन युक्तिः दीयते। दृष्टान्ते यथा न्यूनजले यदि तडागे जलं न्यूनं भवति तस्य उच्छलनं न भवति, तस्य बहिर्निर्गमयितुं तत् न शक्यते केनापि। किन्तु यदानीं तडागे परिपूर्णता भवति तदानीं तस्य प्रवाहः सर्वतोमुखाः स्वरसतोऽपि भवन्ति। केनापि अप्रेरितेन जलं सर्वतः प्रस्रवति प्रवहति। सैषा स्वनियतेर्बलात् तत्र भवति नियति। तत्र नियतिः नियतितत्वम् अत्र व्याख्यातं। नियतेरनन्तरं भवति रागः। इत्थं भवति तच्चास्य रागतत्त्वात्मकं वपुः। तत्रापि च तथा रागा भास एव स धार्यताम्। तदनन्तरं तस्य रागः भवति। रागे अस्माभिः पूर्वं पठितं। रागः भवति रागपरमेश्वरे तत्र चिदात्मनि रागादीनां तत्र अभावः अवसरः नास्ति। तो कथं रागः? तो कथ्यते हन्तप्रकृते वायं बाधः सङ्गतिमागतः यदा हि चितिरेवेशा सर्वथा संकुचते। चितिः संकोचमापन्ना किं भवति? चित्तं। तो चित्ते भवन्ति रागादिदोषाः। तो सामान्यतया रागादिदोषाः सामान्ये न भवति संविधि, और संकोचमापन्नायां चित्तरूपे परिणतायां भवन्ति रागादिदोषाः। रागादिसंकोच अन्यथापि संकोच हेतु एव रागः। जायते रुद्ररूपैषा दशा संहारिकी क्रिया। ये तो एतावता पठितमासीत्। इदानीं पूर्वसृष्टेषु भावेषु तद्विज्ञानमात्रकं यथा जागृतो रूपात् स्वप्नो भेदेन जायते, किन्तु जागृत पदादीनां प्रत्येकं बहुभेदता निर्णेष्यतो ततो युक्तं सृष्टिरूपेण भासनम्। अतो निज विबोधेन तन्भावान् व्याप्नुवन् विभुः एतैः त्याजयते तां स्वाम् औदासीन्य दशां विभुः। ज्ञानशक्तेरियं जृम्भा तज्ज्ञानस्थितिभाविनः भावा प्रयान्ति पूर्णत्वं विकासि निज तेजसः। परमः खलु संकोचः सद्यो जातपदे भवेत् तदेषां स्वस्वरूपस्य निष्ठा नैव स्म जायते। ज्ञानशक्तेः भवति तत् ज्ञानस्थितिभाविनः भावाः निज तेजसः विकासी निज तेजसः पूर्णत्वं यान्ति। ते भावाः सद्योजातपदे संकुचिता भवन्ति। यदेष स्वस्वरूपस्य निष्ठा नैव स्म जायते येषां सद्योजातपदे येषां निष्ठा स्वरूपस्य निष्ठा तत्र न भवति। विना संविद उपारोहं संघा जड़ो जड़ः अनीलम नीलम इत्यादि व्यवस्था कल्पतां कथः। यावत् संवित् शक्तिरारोहः न भवति उपारोहः न भवति तावत् ये जड़स्य जड़त्वं संघातस्य संघातत्वं नीलस्य अनीलस्य नीलम इत्यादि व्यवस्था तत्र कल्पयितुं न शक्यते। यदोवाच उत्पलगुरुः यथा सदसतां तथा जड़ाजड़ानां न स्वात्म विशेष इति निश्चितम्। उत्पलगुरुः यथा तस्मिन् सद्योजातावस्थायां संविदः उपारोहः न भवति, संविदः उपारोहं विना अनीलस्य नीलत्वम् अजडस्य जडत्वम् इत्यादि व्यवस्था तत्र न भवति। सदसतां तथा तथैव सद् असद्भूतानां सद् असतां सदसतां तथा सद्भूतानाम् असद्भावः जडानाम् अजडत्वं न स्वात्मविशेष इति निश्चितम्।
ये जातं स्पष्टं जातं। जी समझा। तस्माद् बोधभरोल्लास विसृष्ट स्वपरिस्थितिं परस्थितिः यदनुप्राणनां विश्वग वमनानंद सुंदराम। तस्माद् बोधभरोल्लास विसृष्ट स्वपरस्थिति स्वस्थिति परस्थिति किं भवति बोधस्य पूर्णतया यत् उल्लासः भवति तेन तादृशी विसृष्ट स्वपरस्थितिः तादृशी सृष्टिः कीदृशी पुनः चिदनुप्राणा चिदात्मिका चिद इत्यनेन चैतन्येन अनुप्राणिता स्फूर्जिता विश्वग वमन आनंद सुंदराम। विश्वग वमन अत्र सृष्टि विसर्गादि विपेक्षया वमन आनंद सुंदराम। प्रसन्नितिः पाठः पाठभेदः। चिदेक वपुषा विश्वं स्वचिकीर्षश्चिदात्मनि स्वबोध शक्ति वमनात् सदेवो वाम उच्यते। इदानीं सद्योजातं परिभाष्य सद्योजाते कीदृशः संकोचः भवति इति परिभाष्य इदानीं वामदेवः व्याख्यायते। चिदेक वपुषा विश्वं स्वचिकीर्षित चिदात्मनि पुरा वमनात् इति यत् प्रोक्तं वमनात् वामः। चिदैक वपुषा विश्वं चिदैक वपुषा चैतन्य शरीरेण स्वचिकीर्षित स्वचिकीर्षत् चिदात्मनः चिदात्मनि स्वबोध शक्ति वमनात् सदेवो वाम उच्यते। स्वबोध शक्ति ही यतो हि वमति निर्माति विसृजति तेनैव सदेवः वाम इति नामधेयः। स्वबोध शत्सुद्रेकेण स्वबोध शतसु सत्सु उदरेकेण यद्यपि एष प्रयच्छति भावानां स्वभवस्तादृक् तथापि परमार्थता। बोधशक्तेः उद्रेकेण यद्यपि एष भावानां स्वपुः पश्यति तादृक् तथापि परमार्थतः स्वीकर्तुम् इच्छन् संहारं येषां कल्पयते भिदः अतो भेद व्यवस्थायां वामोऽसौ परमेश्वरः। अतः भेद व्यवस्थायाम् असौ परमेश्वरः वाम एव। यस्य टीकायां प्रतिविज्ञाहृदयस्य टीकायाम् अपि देवस्य वामत्वम् एव तावत् प्रतिपादितं। भेद व्यवस्थायाम् असौ परमेश्वरः वाम एव। अत्र सौभाग्य निश्यन्दी तादृग्ज्ञानं प्रतायते सौभाग्यं सोच्यते तेषां भिन्नानां स्वीक्रियैव या भावानां च विचित्राणां भोगाङ्गानां स्वशक्तितः स्वकौतुककला लोकाद् उच्छलन्त्येव या चितिः। सैव स्वभावा रागेण विश्वं रञ्जयते यतः व्यक्तो हि रञ्जयेद् विश्वं व्यक्तिश्चास्य स्वरूपतः। अत्र सौभाग्य निश्यन्द यत् प्रोक्तम् अत्र नाम अस्मिन् वामरूपे परमेश्वरे यत्र सौभाग्य निस्पन्दी तादृग्ज्ञानं प्रतायते तस्य नाम सौभाग्यं भवति। तेषां भिन्नानां स्वीक्रियैव स भेदेषु सत्स्वपि यदि अभेदभावेन अवस्थितिर्भवति तस्य नाम सौभाग्यम्। भावानां च विचित्राणां भोगाङ्गानां स्वशक्तितः स्वकौतुककलालोकात् उच्छलन्त्येव या चितिः सैव स्वभावरागेण विश्वं रञ्जयते यतः। विचित्राणां भावानां स्वशक्तितः भोगाङ्गानां स्वकौतुककलालोकात् स्वकौतुककलया लोकाद् उच्छलन्त्येव या चितिः। चितिः चित्शक्तिर्यत् उच्छलनं भवति सैव स्वभावरागेण विश्वं रञ्जयते यतः। तस्यैव स्वभावतः या रागः भवति तेन विश्वं रक्तं रञ्जयते यतः व्यक्तो हि रञ्जयेद् विश्वं व्यक्तिश्चास्य स्वरूपतः। व्यक्तः भूत्वा स्वरूपतः अस्य व्यक्तिः अस्य नाम यत् भावान् भोगाङ्गानां स्वकौतुककलालोकात् यत् उच्छलनं भवति यद्वा रागस्य स्वभावरागस्य यद् स्वभावरागस्य
विश्वस् व्यक्तिश्चास्य स्वरूपतः सैव प्रोच्छलितावस्था स्वीकारेच्छा भरोदयः तदरश्मिसार सर्वस्वे क्षणं तिष्ठत्यनन्त अनन्यधीः किं नाकर्षति किं नैष न भावयति योगवित् तत एवोच्यते शास्त्रे नारक्तो रञ्जयेदिति। अस्य नाम भवति तदानीम् अस्मिन् दशायां प्रोच्छलितावस्थायां यत्र स्वीकारेच्छा भरोदय स्वीकार ये जनाः यत् सहज समाधि इत्यादिकं ब्रुवन्ति इदानीन्तनाः ये एतां भवति हिन्द्यामपि प्रसिद्धं ये साधु सहज समाधि भली जहाँ जहाँ जाऊँ सो परिक्रमा खाऊं पीऊं सो पूजा इति लौकिक प्रबन्धेष्वपि या सहज समाधिर्भवति इहापि तत्र भवति किं चिदात्मैक्य प्रतिपत्त्यदार्ढ्यं जीवनमुक्तिः यद्वा तस्य समाधिः नित्योदित समाधिलाभः तस्य नित्योदित समाधिलाभस्य अत्र तस्यैव निरूपणं भवति। तद्भवति प्रोच्छलितावस्था स्वीकारेच्छा भरोदय सर्वथा वर्तमानोऽपि स योगीमयि वर्तते। तत्र तत् कथं भवति अत्र आगमशास्त्रे तस्य रहस्यं दीयते। तदरश्मिसार सर्वस्वे क्षणं तिष्ठत्यनन्यधि रश्मिसार सर्वस्वे रश्मीनां स्वीकारेच्छा भराः भरस्य यदि उदयः भवति तत् अष्टावक्रगीतायामपि प्रोक्तं न मे भोगार्जने इच्छा न मे भोग विसर्जने। तो इत्थं भोग विसर्जनस्य या इच्छा भवति प्रोच्छलितावस्थायां तत्र स्वीकार इच्छा भरेण यत् उदयः भवति रश्मीनाम् उदयः तासां रश्मीनां सारे सर्वस्वे एकक्षणमात्रं यदि अनन्यबुद्ध्या अनन्यधिया कश्चित् तिष्ठेत योगी किं नाकर्षति किं नैषा न भावयति योगवित् एवं विधाय योगवित् भवति तस्य स सर्वान् आकर्षयितुं शक्नोति सर्वान् तस्य भावनया एव सर्वम् उपतिष्ठति। तत एव उच्यते शास्त्रे नारक्तो रञ्जयेदिति। एतावता राग इत्यस्य नारक्तः रञ्जयेदिति अरक्तः परतत्वे अरक्तः तस्य रञ्जनं न कुर्यात्। यद्वा रञ्जये तत्र लिङ्गी लडर्थे लिङ्ग् भवति नारक्तो रञ्जयति इत्यपि अर्थः। लडर्थे लिङ्ग् अर्थे लटर्थे लिङ्ग् भवति क्वचित् नारक्तो रञ्जयेत् इति नारक्तः रञ्जयति नारक्तः रञ्जयति। रागं विना तस्य स्वीकारेच्छा न भवति। प्रोच्छलितावस्थायां भोगानां स्वीकारेच्छा न भवति। व्यक्तो हि रञ्जयेद् विश्वं व्यक्तिश्चास्य स्वरूपतः तथा कामस्थं काममध्यस्थं कामाङ्कुशपुटीकृतं कामेन साधयेत् कामं कामं कामेषु योजयेत्। तो अत्र नारक्तो रञ्जयेदिति अरक्तः नाम अरक्तः विरक्तः तो सकलकरणेन्द्रियैः विषयान् भुञ्जानः अपि योगी समाहितः भवति। एवं विधा योगी। अस्य कृते शास्त्र आगमवाक्यम् उदाह्रियते कामस्थं काममध्यस्थं कामाङ्कुशपुटीकृतं कामस्थं काममध्यस्थं काम नाम अत्र कामनां बीज एव भवति। यद्वा इच्छाशक्तिः कामस्थं काममध्यस्थं कामाङ्कुशपुटीकृतं कामेन साधयेत् कामान् कामं कामेषु योजयेत्। कामं स्वीकर्तुमिच्छैव तदाच्छादनयोगतः विश्वं साधयति कामी कामतत्त्वमिदं यतः। तो एवं अनया रीत्या कामे स्थितः कामबीजे कामकलायां स्थितः बहुधा कामकलायाः ध्यानं क्रियते। जी स्वामी पदः कामेन साधयेत् कामान् कामं कामेषु योजयेत्। तत्र कामस्थं काममध्यस्थं नाम काम इत्थम् आत्मानं कामस्थं काममध्यस्थं यत् तत्र वर्तते
जी तो काम कलात्मकम आत्मानं ध्यायन् इति प्रोक्तम। काम कला ध्यान प्रसंगे जी आत्मानं काम कलात्मकम ध्यायेत और हृदयम देवी बीजम शक्ति बीजम हृदयत्वेन ध्यायन् जी कृतकृत्योऽहम् इति मत्वा यथा सुखं विहरेत इति सिद्धानां चर्या भवति। जी जी तत्र कामस्थं मन्ये अस्यैव संकेतः। कामस्थं काममध्यस्थं कामस्थं एक कामस्थं कामकला बीजं भवति। जी संप्रदाय कामकला बीजं किं भवति? इकार न न न चतुराक्षरं क्लींकारः। किंकार क्लींकार कामस्थं काममध्यस्थं ककार लकार वर्ज्यं तस्य जी मध्ये ईंकारः। जी जी काममध्यस्थं कामाङ्कुशपुटीकृतं। जी कामाङ्कुशं भवति कुश कामस्थं काममध्यस्थं कामा अंकुश क्रोम क्रोम बीजम जी कामाङ्कुशपुटीकृतं कामेन साधयेत् कामं कामान् कामं कामेषु योजयेत्। तो काम्य प्रसंगे अस्यैव विनियोगः क्रियते इति तन्त्रान्तरे बहुषु तन्त्रेषु लिखितं। कामं स्वीकर्तुम् इच्छैव तदाच्छादनयोगतः विश्वं साधयति कामी कामतत्त्वमिदं यथा। यतो हि ये कामतत्त्वमेव तो अनेन कामी कामी अत्र कश्चित् योषिदादि प्रसक्तः कामी नाभिप्रेतः। कामी नाम कश्चित् कामना विशेषं मनसि निधाय ये किं वर्तते कृष्णन् महाभागा लोकान् इत्यति लघु ये किं कामकला ध्याने संक्षोभं नयति इत्यति लघु त्रिलोकीम् अप्याशु भ्रमयति रवीन्दुस्तनयुगाम्। त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगाम्। विश्वं साधयति कामी कामतत्त्वमिदं यतः तथा हि परमे स्वात्मनि अध्यास्थ स्थैर्यमंजसा तदुच्छलित संबोध कला संचादन क्रमात् कामं विश्वम कामांकुशाधीनं किंकरत्वेन भासति अध्यात्म सिद्धया युक्त्या त्वनयैव निजोदये। तो अत्र परमे स्वात्मनि अध्यास्य स्थैर्यम् अंजसा स्थैर्यम् आस्थाय तदुच्छलित संबोध कला संचादन क्रमात् यथा सर्वादौ संविदः संविद्युदैति तदनन्तरं तस्य संवित् संबोधस्य कलायाः संचादनक्रमेण किं भवति कामः। आदौ भवति ज्ञानं तदनन्तरं भवति इच्छा तदनन्तरं भवति क्रिया। तत्र विश्वं कामाङ्कुशाधीनं किंकरत्वेन भासते। सर्वोऽपि जनाः अवलोक्यतां तटस्थ योगी बुद्ध्या योगी दृष्टा यदि अवलोक्यते सर्वं कामेनैव भ्राम्यते। त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगाम्। सर्वो जगति कामेन भ्राम्यते। किं वर्तते मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मनमथ कलाम्। सद्यः संक्षोभं नयति वनिता इत्यतु लघु तस्य वनितादि संक्षोभकत्वम् अतीव लघु फल्गु प्रयोजनम्। त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगाम्। रवि इंदुस्तनयुगां त्रिलोकीमपि आशु भ्रमयति कामकलाया ध्यानेन। विश्वं कामाङ्कुशाधीनं किंकरत्वेन भासते अध्यात्म सिद्ध्या युक्त्या तु अनयैव निजोदये। मनुना अपि तत्र मुमुक्षा जिज्ञासा विविदिशा तत्सर्वम् एषणा तद् इच्छामात्रमेव भवति। इच्छाया विना इच्छाशक्त्या अप्रेरितः किमपि न सिद्ध्यति।
प्राणपुर्यष्टकं देहं व्याप्य विश्वं प्रकर्षति तत्त्वस्य कामतत्त्वस्य प्रकटीक्रियया यतः। ये प्राणपुर्यष्टकं पुर्यष्टकं किं भवति? क्यों जी कृष्ण महाभाग केवी कृष्णन जी? पुर्यष्टकं भवति वेदांति पक्षे अविद्या काम कर्म अंतःकरण चतुष्टयं ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि पंचतन्मात्राणि पंचमहाभूतानि पंचतन्मात्राणि पंचमहा ओम तत्सद्ब्रह्मणे नमः। आगम पक्षे भवति चितिश्चित्तं च चैतन्यं चितिश्चित्तं च चैतन्यं चेतनद्वयमेव च प्राणः कला शरीरं प्राणः कला प्राण शरीरं च पुर्यष्टकम् उदाहृतम्। चितिश्चित्तं च चैतन्यं चेतनाद्वयमेव च द्विप्रकारा चेतना चितिश्चित्तं चैतन्यं द्विप्रकारा चेतना और कला प्राण शरीरम एतेषाम् एतान् आहत्य भवति पुर्यष्टकम्। प्राणपुर्यष्टकं देव अर्थ सूक्ष्म शरीरम स्थूलेक्षिकया अस्य अर्थः भवति सूक्ष्म शरीरं व्याप्य विश्वं प्रकर्षति कः कामः तत्त्वस्य कामतत्त्वस्य प्रकटीक्रियया यतः सिद्धचक्रेष्विदं गोप्यं किं वा न प्रकटीकृतं शून्यात् शून्यानन्दा प्रसृत्यैव बोधः प्रोच्छलितात्मकः। कामकला प्राणपुर्यष्टकात्मकं देहं व्याप्य व्याप्नोति विश्वं प्रकट संचालयति। यदि कोऽपि सर्वेपि जनाः यदि योगिवत् कामं सर्वं लोकेषणा वित्तेषणा पुत्रेषणां विहाय यदि निश्चलः स्वमहिम्नि अवस्थितः स्थीयेत किमपि न भविष्यति। जगति व्यापारः एव न स्यात्। यतोहि कामकलया सर्वो जनाः विश्वं प्रकर्षति विश्वः प्रकृष्यते स्वे स्वे व्यापारे नियोज्यते। तत्त्वस्य कामतत्त्वस्य प्रकटीक्रियया यतः सिद्धचक्रेषु तं गोप्यं किं वा न प्रकटीकृतं शून्यानन्दात् प्रसृत्यैव बोधः प्रोच्छलितात्मनः वर्तमानो निजाशक्तिर्विकारस्यैव विकास्यैव प्रवर्तते यत्रास्य प्रविविक्षास्ति प्रविवित्सात्सि यश्च प्रावृतविद्विभुः सर्वाः शक्तिरसौ भाः ता स्वात्मन्युदरेच्य वर्तते ततश्चिदात्मको देवो न्यगभूत इव भासते। तो सिद्ध चक्रेषु इदं गोप्यम और बहु केनापि न प्रकटीकृतं शून्यानन्दात् प्रसृत्य यह प्रच्छलितात्मकः बोधः भवति सब निजाशक्तिः विकास्य एव वर्तमानः वर्तमान निजाशक्तिर्विकास्य एव प्रवर्तते यत्रास्य प्रविवक्षास्ति यत्रस्य प्रविवित्सास्ति प्रविविक्षा प्रवेष्टुमिच्छा। रामसलाई महाभाग प्रविविक्षा प्रवेष्टुमिच्छा भवति किम्? नहीं वक्तुमिच्छा प्रविवक्षा। अच्छा प्रवेष्टुमिच्छा नहीं विवक्षा में वक्तुमिच्छा स्वामी वक्तुमिच्छा यत्रास्य प्रविविक्षास्ति अत्र पाठान्तरे प्रविवित्सा इति प्रोक्तम्। विवित्सा बोद्धुम इच्छा। जी जी स्वामी बोद्धुम इच्छा। प्रविविक्षा अस्ति यतः प्रावृतविभुः प्रावृतद्विभुः सर्वाशक्तिरसौ भाहता सर्वाशक्तिः रसौ भास्ता स्वात्मन्युदरेच्य वर्तते ततश्चिदात्मको देवो न्यगभूत इव भासते। यदानीम् अस्य प्रविविक्षा और प्रविवित्सा वा प्रविविक्षा वक्तुम इच्छा भवति मध्यमा और पश्यन्ति दशायां मध्यमा दशायां प्रविविक्षा भवति प्रविवित्सा भवति पश्यन्त्यां यतश्च प्रावृतद्विभुः सर्वाशक्तिरसौ भाः स्वात्मन्युदरेच्य वर्तते।
स्वात्मनि उदरेच्य वर्तते तेनैव चिदात्मको देवो न्यगभूत इव भासते। एकान्ततः चिदात्मनः देवस्य न्यग्भावः न भवति, किन्तु न्यग्भूत इव भावते। तत्र प्रविविक्षा प्रविवित्सा वा विवित्सायाः उद्रेकेन तस्य एवं भासते यत् आच्छन्नम् इव भासते। न्यग्भावः अत्र आच्छादनम्। उद्भूतास्तु विभान्त्येताः प्रोन्मेषेच्छा विधिक्रिया अतश्चतुष्कयुक्तौ यद्यपि प्रतिभासते अतः तथापि शक्तिगणना वस्तुतोस्य भवेत् कुतः अत्रैव भावभेदांश निर्मूलन कलायतः। उद्भूतास्तु एताः शक्तयः प्रोन्मेष इच्छा विधि क्रिया प्रोन्मेष इच्छा विधि ज्ञान क्रिया ज्ञानेच्छा क्रिया इत्यादि उन्मेषः यद्भवति अतः चतुष्क युक्तौ यद्यपि प्रतिभासते यद्यपि असौ प्रतिभासते चतुर्भिः युक्तः तथापि शक्तिगणना वस्तुतोस्य भवेत् कुतः अत्रैव भावभेदांश निर्मूलन कला यतः भावभेदांशस्य निर्मूलन कला भवति अस्मिन्। अतैव अस्मिन् परमेश्वरे प्रकाशरूपे शक्तिगणना वस्तुतो न भवति। स्थितस्तस्य समाचारो लोकातिक्रान्तगोचरः अनंत शक्ति वैचित्र्याद् अत्राप्युच्चाटनादयः संहार लीला भूयिष्ठा अपितास्ताः क्रिया स्थिता तदित्थं ज्ञानशक्त्यन्ते भावानां वपुषि स्थिते क्रियाशक्तिरथान्त्यैव तान् संहरति सादरम् यथा सूक्ष्मतमा शक्ति उन्मेषाख्या पुरा विभो सृष्टव्य भावौ स्थौल्येन स्थूलाकारेण भासते तथैषा शक्रिया शक्तिर्यस्यां भावानिमेषिता स्वस्वरूपा स्थितिः कापि पूर्णैव प्रविजृम्भते ननु वस्त्येव क्रिया यस्यां भेदः प्रत्यवभासते सैवं सर्वा क्रिया भेदं प्रत्युत प्राग्व्यपोहति। तथा हि भेदभूमौ ये काष्ठज्वलनतण्डुलाः तैव पाकाविष्टस्त्वे भेदं प्रोज्झन्ति सादरम्। यथा भेदभूमौ ये काष्ठ ज्वलन तण्डुल इत्यादीनि ये आसन् भेदभूमौ ते पाकाविष्टत्वे पाकक्रियायाम् आविष्टाते भोजं भेदं प्रोज्झन्ति सादरम्। यदि भिन्नस्वरूपास्ते पाकैक्यं तत्कथं भवेत् यदि तेषां भेदः ये ज्ञानेच्छा क्रिया इत्यादि शक्तीनां चतुर्णां परमेश्वरे अभेदेन एव अवस्थितिः इत्यस्मिन् अस्मिन् विषये दृष्टान्तः दीयते। काष्ठज्वलनतण्डुलानां भेदभूमौ ये काष्ठज्वलनतण्डुलाः सन्ति पूर्वमेव ते सर्वे पाकाविष्टा ते यावत् पाकं भवति तावत् ते भेदभूमौ प्रविष्टा। पाके सिद्धे सति तेषां भेदः नावशिष्यते। यदि भिन्नस्वरूपास्ते पाकेक्यं तत् कथं भवेत् यदि भिन्नं स्यात् तर्हि पाकेन ये काष्ठ तण्डुल अग्नि इत्यादीनाम् ऐक्यम् ऐक्यै असति पाक्यं पाकः न सेत्स्यति। भिन्नरूपा इति एवं मोहनीयं यदि क्वचित् काष्ठं न्यस्यं क्वचित् अग्निः प्रज्वलति क्वचित् चुल्लिकायाम् उपरि भाण्डे तण्डुलानि न्यस्तानि तर्हि न भविष्यति। यदि येषां संघाटे ऐक्ये सतीव पाक्यं सिद्ध्यति एवमेव एतेषां त्रिस्रीणां चतुर्णां वा परमेश्वरे अभेदभावेन अवस्थितासु सत्सु एव पाक्यं तिष्ठति सिद्ध्यति। भिन्नं स्वरूपमङ्गानां न हि युक्त्योपपद्यते ननु पाकेन कश्चित् स यत्तन्नाना स्वरूपकम्। भिन्नस्वरूपम् अंगानां युक्त्या न उपपद्यते। एवं इदानीं दार्ष्टान्ते उच्यते अंगानां भिन्नं स्वरूपं युक्त्या न उपपद्यते ननु पाकेन कश्चित् स यत्तन्नाना स्वरूपकम्। ज्वलन क्लेद दाहादि तत्पाक इति शब्द किं नाम पाक इति ज्वलनं क्लेदनं क्लित्तिः भवति येषां तण्डुलानां कोमलीभावः इत्येव क्लेदः यद्वा जलेन आप्यायनं क्लेद दाहादि तत्पाक इति शब्दते।
भिन्ना एव क्रिया सर्वा फलमेकं प्रतिष्ठिता पाक इत्युच्यते नान्या क्रिया नामास्ति काचन एतदेव कथं भव्यः एकं फलमभीप्सितं कथं सम्पादयेयुस्ताः पूर्वोक्ता एव हेतुतः ननु लोचन दीपार्थं मनस्कारैरपि रवस्कारैरिति स्फुटम्। रवस्कारे रवः रवः वर्तते, रवस्कारे इति पाठः अपि वर्तते। लोचन दीपार्थं दीपार्थ मनस्कारैरपि मनस्कारैरपि, दीपार्थ मनस्कारैरपि अपि स्थितं जन्यते ज्ञानमेकं तत् तथैवात्र भविष्यति सोऽयं कर्दम सम्मर्द मलिनीभूत विग्रह मरौ मरीचिकाम्भोभिः स्नानेच्छु अभिधावति भिन्न स्वरूपाद यदि एकम अस्ति वस्तुति संभवः। तो मरौ मरीचिकाम्भोभिः स्नानेच्छुरभिधावति जन्यते ज्ञानमेकं तत् तथैवात्र भविष्यति यथा एक एव लोचन दीपार्थम और मनस्कार रवस्कारैः रवस्कार अपि वर्तते। रवः भवति ध्वनिः लोचन दीपार्थ नमस्कारैरपि स्थिति स्फुटं जन्यते ज्ञानमेकं तत् तथैवात्र भविष्यति। ये अस्य पदसंगति सम्यक् न लगति। ननु तेन वादिना आशंक्यते लोचन दीपार्थं मनस्कारैरपि स्फुटं लोचनम लोचनार्थम अवल प्रकाशार्थम दीपार्थम और मनस्कारे अथवा रवस्कारे अपि स्फुटं यत् दीपः भवति जन्यते ज्ञानमेकं तत् तथैवात्र भविष्यति एकम् एव ज्ञानं जन्यते। ये रवहकार इति न स्पष्टम्। जन्यते ज्ञानमेकं तत् तथैवात्र भविष्यति एभ्यः लोचन दीपार्थ मनस्कारैः एक एव ज्ञानं जन्यते तद्वत् जन्यते ज्ञानमेकं तथैवात्र भविष्यति सोऽयं कर्दम सम्मर्द मलिनीभूत विग्रह। तो तथैव अत्रापि तादृशम् एव ज्ञानम् अत्र उत्पत्स्यति। तत् कीदृशं कर्दम सम्मर्द मलिनीभूत विग्रह कर्दमेन धूलि धूसरित विग्रह यदि मरुभूमौ मरुस्थले मरीचिका जले स्नानेच्छुः यदि कश्चित् धावति तो भिन्न स्वरूपादि यदि एकम् अस्ति वस्तु इति संभवः तर्हि कारणभेदेन न भेदः पारमार्थिकः। भिन्न स्वरूपाद यदि एकम वस्तु इति संभवः भिन्न स्वरूपाद यदि एकम अस्ति एक एव वस्तु यत्र संभूयते तत् ईदृशं भवति यत् यथा कश्चित् कर्दम संलिप्तः कर्दमेन पंकेन मलिनीभूत विग्रह मरीचिकाम्भोभिः स्नानेच्छुः सन् धावमानः गच्छेत्। तर्हि कारणभेदेन न भेदः पारमार्थिकः अथ भिन्न स्वरूपं तद् एकं चेत् उपगम्यते। तर्हि कारणभेदेन भेदः पारमार्थिकः नास्ति अथ भिन्न स्वरूपत्वम् एकं चेत् उपगम्यते। स्वभावभेदो भेदाय इत्येतत् तत् त्यक्तं व्रतं भवेत् नन्वित्थं सा क्रिया माभूत् एका काष्ठादि कारणम् इद अग्रे फलं जनयतामेवम् अप्यस्तु नहि नः क्षतिः इति स्यात्। क्षितिः इति स्थाने क्षति इति अस्मिन् बह्व्यः त्रुटयः सन्ति तेन पदसंगतौ बहु बाधा आयाति। ओम श्रीनाथादिगुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धौघं वटुकत्रयं पदयुगं दूतीक्रमं मण्डलं वीरान्ध्यश्च चतुष्षष्णवगं वीरावली पंचगं श्रीमन्मालिनी मंत्रराजसहितं वन्दे गुरोर्मण्डलम्। ओम नमो अहमर्थाय
लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। तो एतावत् अस्मिन् शिवार्गमणिदीपिकायाम् और श्रीकण्ठभाष्ये विषयत्वं प्रयोजनत्वं च मीमांसितम्। तत्र शिवत्वं परिच्छेदस्य ब्रह्मणः परिच्छेदाभावः अस्माभिः ह्यः अधीतमासीत्। श्रुतिस्मृतिइतिहासपुराणागमेषु जीवान्यत्वप्रतिपादकवाक्यानां अनन्यत्वप्रतिपादकवाक्यानां च बाहुल्यात् विशेषाद् विधिवाक्यबलाबलन्यायेन अभेदपराणामेव वाक्यानामेव तावत् तात्पर्यं भवति। अच्छा, विचारकक्षायां यदि प्रयोजनं संदिग्धं यदि संदेहः नास्ति तर्हि अपि विचारकक्षां आरोहति। यदि प्रयोजनम् अप्रयोजनं तस्य प्रयोजनं कश्चित् नास्ति तर्हि अपि प्रेक्षावतां विचारकक्षां नारोहति। किन्तु अत्र उभयः संदेहे सति अपि संदेहः अपि वर्तते, सप्रयोजनत्वमपि वर्तते। अतएव विचार्यं सर्वथा समीचीनोऽयं ब्रह्मविषय शास्त्रारम्भः। यस्य ह्यः अस्माभिः सम्पूर्णम् अधीतं जिज्ञासाधिकरणम्। अद्य केवलं शिवार्गमणिदीपिका अधीयते। यदसन्दिग्धं प्रमाणयुक्त्याभास प्रतिभासवशात् अत्र वेदान्तशास्त्र विचारस्य संदेहास्पदत्वं कथं? प्रमाणाभासाः नैयायिकादि उन्नीता अन्यष्टगुणत्वादि दिनेश्वरादि साधकानि अनुमानादीनि, ये अष्ट गुणाः पदार्थाः युक्त्याभासाः तत्तद् अनुग्राहकलाघव तर्कादयः प्रमाणाभासा। प्रमाणाः अपरा भवति प्रमाणाभासः। प्रमाणाभासा ज्ञायन्ते भवतः? प्रमाण युक्ति आभास प्रतिभासवशात् प्रमाणाभासाः नैयायिकादि उन्नीतानि अष्टगुणत्वादि न ईश्वरादि साधकानि अनुमानादीनि, ते भवन्ति प्रमाणाभासा। युक्त्याभासाः तत्तद् अनुग्राहकलाघव तर्कादयः। प्रमाणाभासे समर्पकाः तर्कादयः भवन्ति युक्त्याभासा। पूर्वं श्रुतिविप्रतिपत्त्या ब्रह्मणि संदेहो दर्शितः। ब्रह्मणि श्रुतिविप्रतिपत्त्या तत्र बलाबल भेद प्रतिपादक श्रुतीनाम् अवान्तरवाक्यानाम् और अभेदपराणां श्रुतीनां महावाक्यानां च तेषां बलाबलादि विचारः निर्णयः तद्भवति श्रुतिविप्रतिपत्ति। श्रुतिविप्रतिपत्त्या ब्रह्मणि संदेहो दर्शितः। इदानीं वादिवेद प्रतिपत्त्या इति विशेषः। पुरा एकवारम् आगतः। यतो हि संदेहाभावात् ब्रह्मणि विचार्यत्वं नास्ति। अस्ति संदेहः, तत्र श्रुतीनाम् उदाहरणं प्रोक्तम्। इदानीं श्रुतीनाम् उदाहरणेन इदानीं भवति संदेहास्पदत्वं, संदेहः वादिप्रतिपत्त्या दर्शितम्। प्रयोजनस्य अर्थप्राप्त्यनर्थनिवृत्तिरूपतया द्वैविध्यस्य प्रयोजनोपयुक्तानां ध्यानसाक्षात्कार परमेश्वर प्रसादानां द्वारीभावस्य प्रापकानि श्रुतिवाक्यानि उदाहरति ब्रह्मविद् इत्यादिना। पूर्वं नाम अस्य पूर्वे अध्यायेन पूर्वप्रकरणे तत्र ब्रह्मणः ब्रह्मणि असन्दिग्धत्वात् विचार्यत्वं नास्ति इति प्रतिपादितम् आसीत्। तो तत्र विचार्यत्वं कथं नासीत्, तत्र विचार्यत्वम् एव तत् कथं साधितम्? अतः समीचीनोऽयं। पुरा एकवारम् अस्मिन् बहु पौर्वापर्य अवलोकनम् अपेक्षते। यतो सर्वथा
तत्र प्रोक्तम् अथ सर्वथा विचारणीयः समीचीनोऽयं ब्रह्मविषयशास्त्रारम्भः तत्र प्रोक्तमासीत् सर्वथा विचारमर्हति। तो संदेह इदानीं वादिप्रतिपत्त्या उच्यते प्रयोजनस्य अर्थप्राप्त्यनर्थनिवृत्तिरूपतया। वादिप्रतिपत्त्या प्रोक्तं प्रमाण युक्ति आभास प्रतिभासवशात् संदेहास्पदं ब्रह्म विषयो भवति। द्वैविध्यस्य प्रयोजनोपयुक्तानां ध्यान साक्षात्कार परमेश्वर प्रसादानां द्वारद्वारी भावस्य ध्यान साक्षात्कारः द्वारः द्वारः परमेश्वर प्रसादः द्वारी एवं द्वारद्वारी भावस्य च प्रापकानि श्रुतिवाक्यानि उदाहरन्ति ब्रह्मविदिति। ब्रह्मविदाप्नोति परम् ज्ञात्वा शिवं शान्तिमत्यन्तमेति ईशं तं ज्ञात्वा मृता भवन्ति तमक्रतुः पश्यति वीतशोको धातुः प्रसादात् महिमानमीशम्। ब्रह्मविद् हृदय गुहायां ब्रह्मोपासकः परं निर्तिशय ब्रह्मानन्दरूपं प्रयोजनं प्राप्नोति इत्यर्थः। तदेशाभ्युक्ता इत्युदाहृत्य ऋचा विवृतत्वात् अनेन अर्थप्राप्तिरूपं प्रयोजनम् उक्तम्। ज्ञात्वा शिवमित्यनेन अत्यन्तं शान्तिम् आत्यन्तिकीं दुःखनिवृत्तिं प्राप्नोति इति अनर्थनिवृत्तिरूपं प्रयोजनम् उक्तम्। ईशन्तं ज्ञात्वा इत्यनेन अमृताः अमरधर्माण इति पुनरावृत्तिराहित्य उक्त्या ब्रह्मानन्दानुभवस्य प्रयोजनस्य स्थायित्वम् उक्तम्। तमक्रतुम् इत्यनेन अणोरणीयान् महतो महीयांसम् इति अल्पाधिक शरीर तत्तद प्राणी हृदय गुहोपाधि अनुसारेण अणुमहत्तया प्राकृत महिमवन्तम् ईशं धातुर्जगद्धारकस्य तस्यैव प्रसादात् वीतशोकः सन् पश्यति इति ब्रह्मलोक प्राप्त्यनन्तरम् अनन्तरभाविनी स एतस्मात् जीवघनात् परात् परं पुरुषयं पुरुषम् ईक्षत इति श्रुत्यन्तर प्रसिद्धे निरतिशयानंदात्मक ब्रह्मदर्शन रूपे सकल दुख निवृत्ति रूप पूर्वके परम प्रयोजने साक्षात् कारणं तस्यैव परब्रह्मणः प्रसाद इति दर्शितम्। एवं भवति द्वारद्वारी भावः। आत्मानमरणिं कृत्वा इत्यनेन पंडितः श्रवणमनन संजात परमात्मनिश्चयः परमात्मानं हृदय गुहायाम् अधरारणि स्थाने निधाय परमात्मानम् अधरारणि स्थाने निधाय तस्य वाचकतया तदुपरि निधेयत्वेन आत्मानं मरणिं कृत्वा प्रणवं चोत्तरारणिं उपवर्तते। आत्मानमरणिं कृत्वा कठोपनिषत् आत्मानमरणिं कृत्वा प्रणवं चोत्तरारणिं तु हृदय गुहायाम् अधरारणी स्थाने निधाय तस्य वाचकतया तदुपरि निधेयत्वेन यावदुपासनमावर्तनीयत्वेन चोत्तरारणी स्थाने प्रणवं निवेश्य ध्यानरूप निर्मथनात् हेतुः तत्र निर्मथनं भवति ध्यानं पाशं दहति पंडितः अर्थान्तरे पापं दहति पंडितः। अत्र पाशम् इति सुसंगतं। पाशं नाम मलमाया कर्म रूपं दहति। अत्र मल माया कर्म पाशं मलं मलमाया आणवं मायेयं कर्मण रूपं पाशं दहति। ब्रह्मविदाप्नोति इत्यादि श्रुत्यन्तरोक्तस्य वेदनस्य ध्यानरूपत्वं निर्मथनत्वेन अध्यवसितस्य ध्यानस्य दग्धृत्वे वन्यस्थानीय साक्षात्कार रूप द्वारसापेक्षत्वं च दर्शितम्। ज्ञात्वा देवमित्यनेन ये एकैकत्र या काचन श्रुतिः उदाहृताः तासां सप्रयोजनत्वम् अत्र प्रासंगिकं संक्षेपेण प्रस्तूयते। ज्ञाताद्वयमित्यनेन मलमाया कर्मरूपतया पाशबाहुल्यं दर्शितम्। आदिपदेन भिद्यन्ते हृदयग्रन्थिरित्यादीनि श्रुत्यन्तराणि संगृहीतानि परीक्षलोकानित्यादेः पूर्वपक्षी उत्प्रेक्षित अर्थपरत्वकल्पनम् अप्युक्तम्। ततः तद्यथेह कर्मचितो लोक क्षीयत इत्यादिना श्रुति प्रदर्शित कर्म प्राप्य स्वर्गादि सकल लोकानित्यत्व
प्रतिपादनपरतया हम्म, एव तदर्थप्रत्यभिज्ञया अवधार्यमानत्वादिति द्रष्टव्यम्। अत्र अयम् अधिकरणार्थसङ्ग्रहः। संग्रह इतः अग्रे संक्षिप्य अस्य अधिकरणार्थम् अधिकरण एकसूत्रं तत् सूत्रम् एव अधिकरणम्। तो अत्र अधिकरणम् आत्मा ब्रह्मेत्यधीतः स्फुरति स तु यदा सदा निर्विशेषः सचेत् स्यात् तस्यातीतस्य बुद्धेः सरणिमिह न यैः का परिच्छेदवार्ता तस्य द्विविधः अपि परिच्छेदः तत्र नास्ति। तद्ज्ञानात् सर्वजीवा वर्णनिरवधि द्रव्यपाशात् पाशानिवृत्तेः को वा मुक्तेः प्रसङ्गस्तदविषयफलं ग्राह्यमेतत् न शास्त्रम्। पूर्वपक्षः एकस्मिन् अस्मिन् श्लोके पूर्वपक्षः उदाहरति। ब्रह्मय्यर्थानुगत्या निरतिशयगुणं तत्कथं जीवयेवेत्युक्तं श्रुत्या तदन्नं मन इति च कथं चोक्तमित्यादि चिन्त्यम्। अर्थानुगत्या निरतिशयगुणं जीवः भवितुं न शक्नोति। जीव एव इत्युक्तं श्रुत्या तदन्नं मन इति कथं अन्नं ब्रह्मेति व्यजानात् मन ब्रह्मेति विजानात् प्राणो ब्रह्मेति इत्यादि श्रुतिषु च कथं चोक्तम् इत्यादि चिन्त्यम्। तत्र जीवः और जीवस्य नानात्वं न अपेक्षितम्। ध्यातस्य अस्य प्रसादात् प्रतिपशुनियता अनन्तशक्तिरमलस्य क्षीयेतेकैकशक्तः तदिह न विषये नैव साध्येप्ययुक्तिः। तत्र एकस्य एव मोक्षे सर्वेषां मोक्षः कथं न भवति। एकस्य एव पाशात् एकस्य एव पाशक्षये सर्वेषां पाशक्षयः कथं न भवति। तदन्नं मन इति च कथं चोक्तमित्यादि चिन्त्यं। ध्यातस्यास्य प्रसादात् प्रतिपशुनियता अनन्तशक्तिरमलस्य क्षीयेतेकैकशक्तिस्तदिह न विषये नैव साध्येप्ययुक्तिः। तो एकैक शक्तिः तदिह अस्मिन् विषये साध्ये तत्र शक्तिरमलस्य क्षीयेत एकैक शक्तिः तदिह न विषये नैव साध्येप्ययुक्तिः। एवं उत्तराधिकरणेषु अपि पूर्वोत्तरपक्षसङ्ग्रह श्लोकाः चतुर्मतसारे अस्माभिर्निबद्धा द्रष्टव्याः इति जिज्ञासाधिकरणम्। ओम नमो प्रणवार्थाय अस्य ध्यातस्य अस्य प्रसादात् प्रतिपशु नियतानंत शक्तिरमलस्य तत्र ये पट इत्यस्य उदाहरणं दत्तम्। क्षपितपाशपटलः इति पाशपटल इत्यत्र पटलं नाम चक्षुपिधानं यद्भवति यस्य चक्षुंसि पिहितानि तस्यैव पटस्य प्रमुखे सति तस्यैव दृष्टिलाभः भवति। एकस्य पटोद्घाटने सति सर्वेषां दृष्टिलाभः न भवति। यस्य पटोद्घाटनं भवति तस्यैव दृष्टिलाभः भवति। अतः एव एकस्यैव पाशपटलस्य क्षयेण सर्वेषामपि मोक्षः न भवति इति अत्र द्वितीये युक्तिः दत्तम्। रामसलाही जी गता किम्? इदानीम् अस्य पाठः चलिष्यत्। किञ्चित् रहस्य नागत इदानीं रामसलाई जी गता। नेट प्रॉब्लम। अच्छा नेट प्रॉब्लम आसीत्। जस्ट अच्छा चलो किञ्चित् मया अस्य श्रीगणेशः क्रियते। चत्वारिंशत् मिनिटं यावत् तेषां चलिष्यति। मातृका किं नाम ये किम् आसीत्? मालिनी विजयवार्तिकम् और त्रिपुरा रहस्यम्। तो सार्ध घटिका यद्वा सपाद घटिका पर्यन्तं समयः मिलिष्यति प्रतिदिनं।
ओम नमः कारणानंद रूपिणी परचिन्मयी विराजते जगच्चित्र चित्रदर्पण रूपिणी जयत्येषा परा श्रीमत्त्रिपुरा सर्वसाक्षिणी या सेवकानुद्धरति संस्कृतेर्गुरुरूपिणी नत्वा विघ्नेश्वरं देवं त्रिपुराया रहस्यगे ज्ञानस्यस्य तात्पर्य दीपिकेयं प्रतन्यते ज्ञानखण्डमहाबोधिं गुरवाप्लवमाश्रिताः तितीर्षुरश्मि श्रीदेवी पदनाविकसंगते। अच्छा, ये टीका श्वः अध्यापयिष्यति रामसलाही। कृतं कश्चित् नारदै तत् सावधानेन चेतसा माहात्म्यं त्रिपुराख्याय यच्छ्रुतिः परसाधनम्। श्रोतुरभिमुखी मुखयितुं श्रुतिम् इत्यादि। अथ ते कथयाम्यद्य ज्ञानखण्डं महाद्भुतं यच्छ्रुत्वा न पुनः क्वापि मनुष्यश्लोकमृच्छति। रामसलाही महाभागा अध्यापितम्। इदं 40 फलानि यावत् भवतां पाठः चलिष्यति। यः खलु हारितायनो भगवान् रामसलाही जी संप्राप्त। नारायण इदानीं ततः न संज्ञा किंचित समयः लगति। यः खलु हारितायनो भगवान् दुःखपङ्कनिमग्नजनोद्दिधीर्षया त्रिपुरा रहस्यम् इतिहासो उत्तमं पद्मरूपं पद्यरूपं सन्दृब्धवान्। तत्र च मुख्यं विवक्षितं परमपुरुषार्थसाधनमेव विज्ञानं। तदादौ तत्साधनाग्र्य भक्तिनिदानं माहात्म्यखण्डमारचय्य सम्प्रति माहात्म्यश्रुत्यादि परिणताधिकाराणां जिज्ञासूनां स्वात्मतत्त्वावगमाय प्रारीप्सितं ज्ञानखण्डं निर्विघ्नेन समापयितुं प्रकरणप्रतिपाद्य स्वात्मदेवता नमनरूपं मङ्गलं सम्प्रदाय प्रवर्तनाय ग्रन्थत्वो रचयति। ओम नमः इति। ये अस्य पूर्ववर्तिनः श्लोकाः अपि येषामेव यस्य श्रीनिवासभट्ट महाभागस्य टीकाकर्तुरेव सन्ति। रामसलाही जी संप्राप्ता। ये केवलं लॉगिन कृत्वा क्वचित् प्रस्थितः इति प्रतीयते। तावत् भवता अग्रे पठ्यते। भवता प्राप्तं त्रिपुरा रहस्यम्। ओम नमः इति कारणात्मको यः आनन्दः अविशेषात् सर्वकारण ब्रह्मानन्दः स एव रूपमस्याः एवं विधा परा अनविच्छिन्नया चित्तन्मयी तदेक रूपा तथा जगदेवा अद्भुत चित्रं तस्य दर्पणवत् प्रतिबिंबाशयं रूपमस्याः एवं रूपा ओंकार निर्देश्य या विराजते विशेषतद्रूपेण सामान्य रूपेण च प्रकाशते तस्यै नमः। अनविच्छिन्न चित्तत्वं शास्त्र प्रमेयं तदेवानंदमयं जगत्कारणं न प्रकृत्यादि दर्पणे प्रतिबिंबवत् तस्यामेव जगच्चित्रभासनमिति समस्त शास्त्रार्थ गर्भितं श्लोकतात्पर्यम्। अत्र खण्डत्रयमपि महात्म्यज्ञानचर्यात्मकं तस्य चर्याखण्डम् अपि चर्याखण्डम् अपि मया प्राप्तं। पुरा केवलं महात्म्यखण्डं ज्ञानखण्डं च मिलति स्म, केनचित् विदुषा चर्याखण्डम् अपि प्राप्तं। शिवशक्ति प्रणव संपुटितम् ओं नम इत्यारभ्य त्रिपुरैव
ह्रीमति समापनात् तस्येदं तात्पर्यं शिवशक्तिरूपमखिलं जगत् स्वात्मचित्तत्वमात्रम् इति बोधनार्थमिदं प्रकरणमिति। प्रकरणम् श्रुतं क्वचित् नारदे तत् सावधानेन चेतसा माहात्म्यं त्रिपुराख्याय यच्छ्रुतिपरसाधनम्। आद्येऽध्याये सूतमितपद्यैः कटभयवर्गभवैरिह पिण्डान्त्यैरक्षरैरङ्काः नेत्रे शून्यं ज्ञेयं तथा स्वरे केवले कथिते इति भास्कररायेण स्वकीयनाथ नवरत्नमाला मञ्जूषायाम् उद्धृतश्लोकस्य प्रामाण्येन सद इति वर्णाभ्याम् अङ्कयोगः सकारः सप्तमः भवति तकारः षष्ठः भवति। अङ्कानां वामदो गतिः इति कृत्वा षष्टि षट्सप्तति श्लोकात्मक आद्योध्याय इति सूच्यते। सत इति संकेत अक्षराभ्याम् एवमेव अन्यत्रापि अध्यायटीकारम्भेषु ज्ञेयम्। पूजाद्युपासने शुद्धचित्तस्य रामस्य विचारोदय उच्यते। रामः परशुरामः चित्तस्य रामस्य परशुराम भगवान् हारितात् श्रोतारमविमुखयितुं श्रुतमित्यादि तथा अथ ते कथयाम्यद्य ज्ञानखण्डं महाद्भुतं यच्छ्रुत्वा न पुनः क्वापि मनुष्य श्लोकमुच्यते। महाद्भुतत्वमेवाहं यच्छ्रुत्वेति वैदिकं वैष्णवं शैवं शाक्तं पाशुपतं तथा विज्ञानं सम्यगालोच्य यदेतत् प्रविनिश्चितम्। प्रकृतज्ञानस्य सर्वोत्तमत्वं वक्तुमाह वैदिकमिति। वैदिकमौपनिषदं वैष्णवं पाञ्चराक्तोक्तं। सर्वेभ्यः आगमानुयायिभ्यः उपनिषद श्रुतिपदस्य उपनिषत्सु एव उपचारः इति स्वीकृतम्। तथैव वैदिकम् इति उक्ते सति औपनिषदम् एव। वैदिकम् औपनिषदं, वैष्णवं पाञ्चरात्रं, शैवं षडर्धशास्त्रीयं, शाक्तं महोच्छुष्माद्युक्तं। ये महोच्छुष्म तंत्रम् इदानीं न मिलति। अस्य काचन एव उद्धृतानि वाक्यानि सन्ति तन्त्रालोके, किन्तु सम्पूर्णं महोच्छुष्म तन्त्रम् इदानीं न प्राप्यते। पाशुपतं कामिकोक्तम्, अत्र कश्चित् प्रमादः जातः। कामोकोक्तं कामिकोक्तं, कामिक पाशुपतं कामिक। विज्ञानम् आत्मस्तत्व निश्चयाय निश्चायक उपपत्तिजालम्। अत्र वैदिकं वैष्णवं शैवं शाक्तं पाशुपतं विज्ञानं सम्यगालोच्य एतान् तन्त्रान् सम्यगधीत्य आलोच्य नैतद् विज्ञान सदृशं मन्यद मानसमारुहेत् मया श्री दत्तगुरुणा भार्गवाय निरूपितम्। तो एतद् विज्ञान सादृशम् इदानीं ये वक्ष्यमाण त्रिपुरा रहस्य ज्ञानखण्ड सदृशं किमपि अन्यत् मम मनसि नारोहति। पठ्यतां। सर्वोत्तमत्वादेवाः नैतदिति दत्तगुरु निरूपितं यथा मानसम् आरुहेन तथान्यदित्यर्थः। उपपत्त्युपलब्धिभ्यां समेतं बहुचित्रितम् अत्रोक्तेनापि नो वेद यदि कश्चित् विमूढधीः उत एवं तदाह उपपत्तिति। उपपत्तिर्युक्तिः उपलब्ध अनुभवः। बहुकथा चित्रितम् अत्रोक्तं ज्ञानं चित्तमारुहे देवेति व्यतिरेकमुखेन दृढयति अत्रेति। स केवलं दैवहतः स्थाणुरेव न संशयः न तस्य स्यादपि ज्ञानं साक्षात् शिवनिरूपितं
अत्र वक्तुरेव तज्जाड्यं यत्र श्रोता न बुध्यते स केवलं देवः तस्थाणुरेव न संशय यस्य साक्षात् शिवनिरूपितं ज्ञानं यस्य न उत्पद्यते शिवे शिवः यदि गुरुः तर्हि कवराकः ज्ञानम् अधिगन्तुं न शक्ष्यति तथापि यः ज्ञानम् आसादयितुं न शक्नोति आसादयितुं स केवलं दैवहतः देवेभ्यः शप्तः प्रस्थाणुः जड एव तत्ते शृणु समाख्यासे ज्ञानखण्डात्मना स्थितम् अहो सदा मद्भुतं हि वृत्तं सर्वगुणोत्तरम् तद्ज्ञानखण्डात्मना स्थितं शास्त्रं सर्वज्ञकल्पं नारदं स्वस्वास्मादाख्यानं शुश्रूषन्तं स्तौति अहो इति सर्वगुणैः उत्तरं श्रेष्ठम् यन्मत्तोऽप्येष देवर्षि शुश्रूष्यतपि किञ्चन अनुग्राहगता चैषा सतां सहज संभव एषा शुश्रूषा यथा अग्राणोल्लासगता मृगनाभे स्वतस्थिता एवं दत्तात्रेयमुखात् श्रुत्वा माहात्म्यवैभवम् एवं माहात्म्यखण्डोक्तवत् त्रिपुरारहस्य माहात्म्यखण्डम् वाराणसी से गाड़ी तत्र दृष्टं माहात्म्यखण्डं मिलति पृथगपि मिलति रामः सर्वजना रामो जामदग्नस्वभाषयः भक्त्या परितसच्चित्तत् तूष्णीं किञ्चित् बभूवः रामः सर्वजना रामो सर्वेषां जनानाम् आरामः स जामदग्न्यः अत्र जामदग्निः रामः हारीतं प्रति गतः हारीतः भगवान् हारीतः ऋषिः भगवते परशुरामाय एनम् उपदिष्टवान् स च पुनः हारीतः नारदस्य सकाशात् यथा अधिगतवान् तथा अस्मै ज्ञापयति स्म अथ साद्य बहिर्वृत्तिं भरितानन्दलोचनः रोमाञ्चपीवर वपुः स्वान्तरानन्द निरभरः आनंद आनंदाश्रु स्वीय आंत्रो भक्तिजनितो य आनंदः तेन निग्रह पूर्णः न दत्तात्रेयस्य सकाशात् हारितः भगवान् दत्तात्रेयस्य सकाशात् एनं शास्त्रम् अधीतवान् अग्रे हर्षेमायन रोमकूप विभेदान निर्गमन्निव प्रणनाम दत्तगुरुं दण्डवच्चरणान्तिके स्वान्तरमायन यो हर्षः स रोमकूप विभेदात् निर्गमन्निव रोमाञ्च पीवर वपुरिति संबन्धः उद्धाय हर्षभरित प्राह गद्गद सुस्वरः धन्योऽहं कृतकृत्योऽहं श्रीगुरो त्वत्प्रसादतः यत्प्राह तदैवाह धन्य इति यस्य मे करुणा सिन्धुस्तुष्टः साक्षात् गुरुः शिवः यस्मिन् सुष्टे ब्रह्मपदमपि स्यात् तृणसंविदं मृत्युरप्यात्मदां याति यस्मात् तुष्टात् गुरोर्ननु मम अकाण्डा देवगुरु सोऽद्य महेश्वरः गुरुदोषहेतुको मृत्युरात्मतां यातीति अकाण्डात् अनिमित्तेन स बहुप्रयासेन तोषणीयः मन्ये सर्वं मया प्राप्तम् इत्येव कृपया गुरोः नाथमाहात्म्यमखिलं श्रुतं त्वत्कृपयाधुना गुरुं प्रत्याह नाथेत्यादि तामुपासितुमिच्छामि त्रिपुरां परमेश्वरीं तदुपास्ति क्रमं ब्रूहि मह्यं सुकृपया गुरो इति सम्प्रार्थितो दत्तगुरुरारक्ष भार्गवे योग्यतां त्रिपुरोपास्तौ सच्छ्रद्धा भक्तिबृंहितां क्रमेण दीक्ष्यामास त्रिपुरोपास्ति हेतवे जामदग्नोऽपि सम्प्राप्य त्रैपुरं दीक्षणं शुभम् सर्वदीक्षा समधिकं पूर्णतत्त्वप्रबोधनं मन्त्रयन्त्र वासनाभिरन्वितं निखिलं क्रमं मंत्रयंत्रियोर्वासना भावना भेदाः क्रमः पद्धतिः प्राप्य श्री गुरु वक्त्राब्ज रसं
भक्ताब्जात् रसं मधुकरो यथा तृप्तान्तरङ्गमानन्दमादितो भार्गव मोदितो शब्द तृप्तान्तरङ्गमानन्दमोदितो भार्गवस्तदा उपास्ति क्रम जिज्ञासा निवृत्तिस्तृप्तिः तज्जनितानन्दपूर्णत्वान् मोदितो मत्तः श्रीनाथेनाभ्यनुज्ञातस्त्रिपुरा साधनोद्यतः परिक्रम्य गुरुं नत्वा महेन्द्रात्रिमुपाययो तत्र निर्माय वसतिं शुभामतिसुखावहाम् अभूदुपासनो उपासनपरो वर्षद्वादशकं तदा नित्यनैमित्तिकपरपूजा जपपरायणः सदा श्रीत्रिपुरेशान्या मूर्तिध्यानैकतत्परः एवं तस्य अत्यागात् अत्यागात् कालोद्वादशाब्दो निमेषवत् अथैकदा सुखासीनो नाम जामदग्न्योऽनुचिन्तयत् चिन्तयत् पुरा पुरा यत्राह संवरतो मया स्वभ्यर्थितः पथि तन्मया मैव नैव विदितं मनुष्येनापि तदा ननु पुरा रामात् पराजयानन्तरम् एतच्च माहात्म्यखण्डे ज्ञेयं तत्संवर्तोक्तं ज्ञानम् ज्ञानम् संवर्तकाग्नि महासंवर्तक यद्वा रैवत एक आसीत् संवर्तकः कश्चित् निदाघः निदाघगुरुः संवर्तः संवर्त एव संवर्तकः ऋभु निदाघ संवर्तकः इमे अपि श्रीविद्योपासकाः तु न आसन् किन्तु जीवन्मुक्ता अभूवन् अवधूतवृत्त्या स्थिताः तेन संवर्तकेन यद्वा संवर्तकाग्निः कालाग्निरुद्रेण विस्मृतं च मया यस्मात् प्राङ् पृष्ठं गुरुं प्रति माहात्म्यं त्रिपुरा शक्ते श्रुतं श्रीगुरुवक्त्रतः प्रष्टुं विस्मृतम् परन्तु तत्र विदितं यत् संवर्तः पुरा ब्रवीत् मया सृष्टिप्रसंगेन पृष्टं किञ्चित् गुरुं प्रति मया सृष्टि इत्याद्यपि प्रथमखण्डे ज्ञेयम् माहात्म्यखण्डे दशमाध्याये ज्ञेयम् तदा कथकृताख्यानं वर्णयित्वा च मे गुरुः अप्रकृततस्तन्मया तत्तादृशं स्थितम् कुतो नाब्रवीत् तदाह अप्रकृतत इति तादृशम् अविदितम् लोकस्य गतिमेतान्तु न जानाम्यपि लेशतः कस्मादिदं संविदितं जगदाडम्बरं महत् कुत्र वा गच्छति पुनः कुत्र संस्थानं गच्छति अस्थिरं तु प्रपश्यामि सर्वं सर्वत्र किञ्चन अस्थिनं प्रतिक्षण परिणामि व्यवहार स्थिरप्राय कस्मादेतदपीदृशं चित्रां जगद्व्यवहृतिं प्रपश्याम्य विमर्शिनीं विषयस्य अस्थिरत्वे कथं तद्विषयक व्यवहारोऽयं ग्रामो मत्पुत्रार्थं सम्पाद्यते इति स्थिरप्रायो भवति इति विस्मयन्नाह व्यवहार इति अविमर्शनीम् अविचारवतीम् अहो यथान्धानुगतो यन्दश्चेष्टति तादृशः लोकस्य व्यवहारो वै सर्वस्याप्यभिलक्षितः अन्धेनैव नियमाना यथान्धा अंधपरंपरयैव व्यवहार इत्याह अहो इति निर्दर्शनं ह्यात्मकृतिरत्र मे सर्वदा भवेत् नूनं मम शैशवे हि जातं तन्मे न भावितम् अत्र दृष्टान्त स्वस्याचरणम् एव इत्यतः निर्दर्शनम् इति आत्मनः कृतिर्व्यवहार तदेवाह नूनम् इति ते मया कौमारे चान्यथा वृत्तम् अतः बाल्यादिषु नूनं मम शैशवे किं जातं तन्मे न भावितम् कौमारी अन्यथा वृत्तं तारुण्ये ततोऽन्यथा भवति इदानीम् अन्यथैवास्ति व्यापारो मम सर्वथा किमभूतफलमेतेषां तन्न वेदिमि कथञ्चन यद्यत्काले यच्च यच्च क्रियते येन येन वै सम्यगेवेति तद्बुद्ध्वा फलावष्टम्भपूर्वकं फलं किं तत्र संताप्तं केन वा सुखमात्मनः फलावष्टम्भफलप्राप्तिनिश्चयः यच्चापि लोके फलवत् अग्रे पठ्यते यच्चापि लोके फलवदु दृश्यफलं हि तद् न फलं तदहं मन्ये पुनर्यस्मात् करोति सः यच्च फलं धनादि तस्य अविचारेणैव फलत्वमित्याह यच्चेति
प्राप्ते फले फले इच्छावान् पुनर्भूयात् कथं वद यस्मान् नित्यं करोत्येव जनः सर्व फलहे हेलया तस्मात् नित्यं करोति सर्वः जनं जनः सर्वः फल फलेप्सया फलेहया फलेहया फलेप्सया एक ही फलेहया फलस्य इच्छया इच्छया फलेहया फलाभिमत प्राप्त्यन्तरं प्रवृत्तिकारणे इच्छाया एवोदयः कथमित्याह प्राप्तेति फलं तदेव सम्प्रोक्तं दुःखहानि सुखं च वा कर्तव्यविशेषे नो दुःखनाशो वा सुखमेव वा ननु किञ्चित् फलप्राप्तावपि फलान्तरप्राप्त्यर्थं करणं युक्तमेवेत्याशङ्क्य नेति वक्तुं फलस्वरूपं निरूपयति फलमिति अभावस्य सतो न फलत्वं युक्तमित्याह सुखं च वेति कर्तव्यदैव दुःखानां परमं दुःखमुच्यते तत्सत्त्वे तु कथन्ते स्तो दुःखाभाव सुखं च वा दुःखानां मध्ये कर्तव्यदैव परमं महत् दुःखं ते दुःखाभावः सुखं चेति द्वे यथा दग्धा किल अंगस्य पादे पाटीरलेपनं तथा कर्तव्यशेषस्य सुखलाभ इहोच्यते पाटीरश्चन्दनं पाटीरः पाटीरः चन्दनम् एतदेव दृष्टान्तैः उपपादयति यथेत्यादि यथा शराविद्धहृद परिष्वङ्गोप्सरो गणैः तथा कर्तव्यशेषस्य सुखलाभ इहोच्यते सुखलाभ कथं स्यात् यथा शरविद्धगात्रः बाणेभ्यः विद्धः अप्सरसाम् उपगुहनजन्यम् आनन्दम् अनुभवेत् तद्वदेव दुःखेन सम्भिन्नस्य क्वचित् कदाचित् किञ्चित् कत्वे सुखे नास्ति किमपि रोचनीयं नास्ति किमपि रमणीयत्वम् यथा शरावधात् परिश्रामोपसरोगणैः तथा कर्तव्यविशेषस्य सुखलाभे उच्यते यथा क्षया मयाविष्ट नरस्य गीतसंश्रुतिः तथा कर्तव्यविशेषस्य सुखलाभैः उच्यते क्षयाविष्टः क्षयस्य ट्यूबर्क्युलोसिस् इति नामधेयः रोगः वर्तते तत्तु आसन्नमृत्युः तस्य नित्यगृहीतबाधितृत्यादिवत् तत् भवति सुखनस्ते हि लोकेषु ये कर्तव्यतया स्थिताः पूर्णाशया महात्मानः सर्वदेहसुशीतलाः तर्हि कः सुखी इति आकांक्षायाम् आह सुखिन इति न कर्तव्यं तस्य तद्भावो कर्तव्यता इदमेव सुखिनां लक्षणमिति भवः सुखिनमितरस्मात् विवेचयितुमाह पूर्णेत्यादि अन्येषां कर्तव्यविशेषात् अपूर्णः कामिता प्राप्त्यारिक्त आश्रय चित्तं तथान्ये महात्मानः स्वात्मानं न्यूनं मन्यमानाः स्पष्टं चैतद् सार्वभौमोपीन्द्राः स्वात्मानं न्यूनं मन्यते इति मूर्तिमुकुटसत्त्वेऽपि कंठे आराभावेन दुःखानुवृत्तेः न ते सर्वाङ्गशीतलाश्च यदि कर्तव्यशेषेऽपि सुखं स्यात् केनचित् क्वचित् शूलप्रोतेऽपि च नरे स्यात् सुखं गन्धमाल्यजम् केनचित् वस्त्रमाल्यादिना केनचित् वस्त्रम् अहो महच्चित्रमेतत् कर्तव्यशतसङ्कुले सुखमस्तीह यस्यार्थे करोत्येव तत्सदा जनः अहो विचारमाहात्म्यं किं वदामि नृणामहम् अनन्तकर्तव्यशैलाक्रान्ता सुख्यं लभन्ति च यथा सौख्याय एतदे सार्वभौमस्तु सर्वदा तथैव एतदे नित्यम् अभिभिक्षाटने रतः अभिभिक्षाटने रतः प्रसक्तो प्राप्नुतः सौख्यं मन्येते कृतकृत्यताम् ये सप्तद्वीपाधिपति राजा सार्वभौमः राजा यथा जगतीं विजत्य यद् दुःखं सुखं प्राप्नोति तद्वत् भिक्षुकः अपि भिक्षां प्राप्य सुखम् अश्नुते यद्यपि यान्ति सर्वेपि याम्यहं तान् अनुक्रमात् येन विचारितेन मार्गेण क्रमाद् यान्ति तान् अहमनुयामि
उभयोः अविचारितं तत्र बृहत्तौ प्राप्नुतः सौख्यं मन्येते कृतकृत्यतां प्राप्नुतः सौख्यं नाम कृतकृत्यतां मन्यते यद्यपि कृतकृत्यता नास्ति तस्य राज्ञः पृथिवीं विजित्य अपि तात् कृतकृत्यता नास्ति बुभुक्षितस्य भिक्षुकस्य भिक्षाम् अवाप्य क्षुद्निवृत्तिः जन्यं सौख्यमपि परमं सौख्यं नास्ति किन्तु ते भ्रमवशात् राज्ञं जगतीं विजित्य भिक्षामवाप्य उभौ कृत्यताम् अनुभवतः तद्येन यान्ति सर्वेऽपि सर्वेपि याम्यहं तान् अनुक्रमात् येन विचारितेन मार्गेण क्रमाद् यान्ति तान् अहमनुयामि अनालोच्य फलं च यथा धोन्धानुगतस्तथा तदलं मेधयानेन भूयो गत्वा दयानिधिम् अत्र हेतुः फलम् अनालोच्य मेधया अविचारजनित निश्चयेन अनेन विचारेण सह गत्वा यावत् विचारो न नश्येत् तावदिति तात्पर्यम् चलो केवलं पठ्यते निगतेन झटिति जवेन पठ्यताम् विजिज्ञासित जिज्ञास्यो विचिकित्साम्बुधे परं पारं प्रपस्यसे सुलभं गुरुवाक्प्लवमाश्रितः विचिकित्सा संदेहः गुरुवागेव प्लवनौ तमाश्रितः इति व्यवस्व सहसा कामदग्निशुभाशयः प्रतस्थेतद्गिरिवरात् गुरुदर्शनकाङ्क्षया अन्धमादनशैलेन्द्रं पाणाप्य शीघ्रोपश्यत गुरुं पद्मासनासीनं भूभास्वन्तमिव स्थितं प्रणनामपादपीठ पुरतो भुवि दण्डवत् शिरसा पीडयत्पादपद्मं निजकराश्रितम् अथैवं प्रणतं रामं दत्तात्रेयप्रसन्नधिः आशीर्धर्योजयामास समुत्थापयदादरात् वत्सोत्तिष्ठ चिराद्यद्य त्वां पश्यामि समागतं ब्रूहि स्वात्मभौमृत्रं निरामयतया स्थितम् आत्मभवं शरीरादो भवमुत्पन्नम् अतोत्थाय गुरुत्यास पूर्वादृष्टाज्ञभिष्टरः उपविश्य प्रसन्नात्मा बद्धाञ्जलिपुटो ब्रवीत् श्रीगुरो करुणा सिन्धो तत्कृपामृत आप्लुतः कथं सबरिभूयेते विधिसृष्टैर्धामयैः अथेति अप्यर्थः विधिसृष्टैरपीत्यर्थः त्वत्कृपात् मामृतकरमण्डलान्तस्थितं तु मां सन्तापे कथं व्याधिश्चण्डां श्रुतिभीषणः आन्तरं बाह्यमविते कृपया करमण्डलः कमण्डलुः करमण्डलान्तः कमण्डलोः अभ्यन्तरे तत्कृपा अमृतपूर्णकमण्डलोः अभ्यन्तरे स्थितं मां अतिभीषणः व्याधिचण्डांशुः कथं सन्तापयेत न कथमपि इत्यर्थः आन्तरं बाह्यमपि ते कृपया नन्दितं मम सदा स्थितं किन्तु हत्पादाब्जवियुतं विना आन्तरं मनः बाह्यं शरीरं भवत्पादाब्जयोः वियुतिर्योगः नान्यद्रुजामहं किञ्चिदासीन् मे लेशतः क्वचित् मम तद्भवच्चरणाम्भोजदर्शनादत्य वै पुनः सम्पूर्णता समापना सर्वदा श्रीगुरो नमो तत्किञ्चित् चिरसंवृत्तं हृदि मे परिवर्तते आनन्दस्य सम्पूर्णता चिरकालात् हृदि संवृत्तम् उत्पन्नं प्रष्टव्यमिति तत्प्रष्टुं त्वा विवाञ्छामि चिरसंशयितान्तरः आज्ञप्तो भवता अद्याहं पृच्छामि चिकित्सितं प्रष्टव्यार्थे चिरात् संशयितम् आन्तरं मनूयस्य संश्रुत्यैवं भार्गवोक्तं दत्तात्रेयो दयानिधिः सम्प्रहृष्टात्मा सम्प्रहृष्टमना रामं ऊचे प्रीत्याथ भार्गवं पृच्छ भार्गव यत्तेतत्यप्रष्टव्यं चिरसम्पदं तव भक्त्या प्रसन्नोऽस्मि प्रब्रवीमि तवेप्सितम् इति श्रीमदितिहासोत्तमे त्रिपुरारहस्ये ज्ञानखण्डे भार्गवप्रश्ने प्रथमोऽध्यायः अथ तात्पर्यदीपिकायां प्रथम द्वितीयोऽध्यायः श्वः त्याज्ञप्तः ओम भवता ये जातं कश्चित् दीक्षा वर्तते पंचदशी षोडशी बाला दीक्षा वर्तते बाला एव त्रिपुरा
बाला वर्तते किञ्चित् नवाक्षरी ये नवाक्षरी नाम नम ये चंडिका चंडीगढ़। अच्छा अच्छा अच्छा, चंडीगढ़ चंडीगढ़ मंत्र। वाह। हाँ, तरी भवताम् अधिकारः वर्तते। ये ಇದು चंडीपाठं करोमि चंडीपाठी बहुत। करोमि हाँ, तत्र द्विवेद महाभाग जी रामसुलाई जी, स्वामिपद। जी स्वामिपद। ये स्वतः भवता स्वामिचरण। भवता पठ्यते त्रिपुरा रहस्यम्। अद्य प्रथमः जी अस्माभिः अधीतं प्रथमोऽध्यायः। श्वतः भवतां पाठः चलिष्यति जी जी जी। और टीकायाः विचारः, हाँ, किंचित मध्ये भवतां ध्वनि। दुरूहस्थलानां विचारः हाँ वयं जी करिष्यामः। जी भवान् क्वचित् प्रस्थितः अत्रैव जी आसीत्। जी स्वामिचरण। ये प्रथमे खण्डे भवतां ध्वनि न श्रूयते स्वामी तत्र। एवम्। जी इदानीं तु जी। आयाति, इदानीम् आयाति, इदानीं मम ध्वनिः आयाति किम्? इदानीम् आयाति। बहुकालं भवतां ध्वनिः न। इदानीं सम्यक् आयाति आयाति स्वामिपदः। अस्मिन् इदानीम् भवतास्य आयाति। पूर्ववर्ती किं महात्म्यखण्डं कदाचित् अधीतं न वा? महात्म्यखण्डे न कश्चित् न न अधीतं स्वामिपदः। कटकारदृष्टान्तः आसीत्, तत् मया इदानीं विस्मारितं। कटकारदृष्टान्तः, कटकृद्दृष्टान्तः। जी जी। कटकारः, ये कटम् इति कटकार। देशभाषायां अच्छा, चटाई इति कटकारः। कटकारः। जी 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 तस्य स्वामिपदः। तस्य दृष्टान्तः इदानीं श्वतः मया एवं भाव्यतं। ये 40 फलं जी कृत्वा अस्य जी जी ब्रह्मसूत्र श्रीकण्ठभाष्यं, मालिनी वार्तिकम् और त्रिपुरा रहस्यम्, एतेषां तिसॄणां जी ग्रन्थानां किञ्चित् किञ्चित् अध्ययनं करिष्यामः। जी जी स्वामिपदः। चातुर्मास्यपर्यन्तं पूर्णतां भविष्यति। जी जी स्वामिपदः। अच्छा, स्वामिपदः चातुर्मास्यं तत्रैव नवदेहल्यां। नवदेहल्यामेव भविष्यति। जी स्वामिपदः। नवदेहल्यां वा स्यात्, यद्वा ये नवदेहल्यां सिविल् लाइन् कोठी मध्ये भविष्यति, यद्वा उपरि किम् अस्ति, श्रीगङ्गानगरेपि केचन छात्राः ब्रह्मचारिणः कथयन्ति स्म, तत्र कारयिष्यामः। अच्छा अच्छा। जी स्वामिपदः। अच्छा, श्रोत नारायण जी कोटसा प्रणाम स्वामिपदः। नारायण। नमस्ते स्वामी। नमो नारायण। श्रीराम अच्छा अच्छा. അടുത്തത് അതാ